पशुपतये च नम उग्राय च भीमाय च नमो देवराय च वीरेवराय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः सम्भवाय च मयोद्भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पाठ्याय च पाठ्याय च नमः प्रतरराय चोत्तरराय च नमस्तेत्याय च तुल्याय च नमः सुप्याय च पिण्याय च नमः सुकृत्याय च प्रभार्याय च नमः किदुंशिलाय च क्षराय